दुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते धनुजनिरोषिणि दिदिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि जगदम्ब मदम्ब कदम्ब वनप्रियवासिनि हासरते शिखरि शिरोमणि तुंग हिमालय शृङ्गनिजालय मध्यगते मधुमधुरे मधुकैडभगञ्जिनि कैडभभञ्जिनि रासरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि शतखण्डविखण्डितरुण्डवितुण्डितशुण्डगजाधिपते रिपुगजगण्डविदारणचण्डपराक्रमशुण्डमृगाधिपते निजभुजदण्ड निपातितखण्ड विपातितशुण्डभटाधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐरणदुर्मदशत्रुवधोदितदुर्धरनिर्जरशक्तिभृते चतुरविचारधुरीणमहाशिव धूतकृतप्रमथाधिपते दुरितदुरीह दुराशय दुर्मदिदानवदूतकृतान्तमते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि शरणागतवैरिवधूवरवीरवराभयदायकरे त्रिभुवनमस्तकशूलविरोधिशिरोधिकृतामलशूलकरे धुमि धुमि तामरदुन्दुभिनादमहोमुखरीकृत दिग्मकरे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि निजहुङ्कृतिमात्रनिराकृत धूम्रविलोचन धूम्रशते समरविशोषितशोणितबीजसमुद्भवशोणितबीजलते शिव शिव शुम्भ निशुम्भ महाहव तर्पितभूतपिशाचरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते धनुरनुषङ्गरणक्षणसङ्गपरिस्फुरदङ्गनटत्कटके कनकपिशङ्गपृषत्कनिषङ्गरसद्भटशृङ्गहताबडुके कृतचतुरङ्गबलक्षितिरङ्गखडद्बहुरङ्गतटद्भडुके जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सुरललनातदधेयि तधेयि कृताभिनयोदरनृत्यरते
कृतकुकुधो गडदादिगतालकुतूहलगानरते धुतुकुडधुक्कुडधिं धिमितध्वनि धीरमृदङ्गनिनादरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते जय जय जप्य जये जय शब्द परस्तुति तत्परविश्वनुते झण झण झिं झिमि झिं कृतनूपुर चिञ्चितमोहितभूतपते नटित नटार्धनटी नटनायक नाटित नाट्यसुगानरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि सुमनस्सुमनस्सुमनस्सुमनोहरकान्तियुते श्रीधरजनी रजनी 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 रजनीकरवक्त्रवृते सुनयन विभ्रमर भ्रमर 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 भ्रमराधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सहितमहाहवमल्लमतल्लिकमल्लितरल्लकमल्लरते विरचितवल्लिकपल्लिकमल्लिकझिल्लिकभिल्लिकवर्गवृते शितकृतभुल्लसमुल्लसितारुणतल्लजपल्लवसल्ललिते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अविरलगण्डगळन्मदमेदुरमत्तमदङ्गजराजपते त्रिभुवनभूषणभूतकलानिधिरूपपयोनिधिराजसुते अयि सुदधीजनलालसमानसमोहनमन्मथराजसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कमलदलामलकोमलकान्तिकलाकलितामलभाललते सकलविलासकलानिलयक्रमकेलिचलत्कुलहंसकुले अळिकलसङ्कुलकुवलयमण्डलमौलिमिळद्बकुलाळिकले जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते करमुरळीरववीजितकूजितलज्जितकोकिलमञ्जुमते मिलितपुलिन्दमनोहरगुञ्जितरञ्जितशैलनिकुञ्जगते निजगणभूतमहाशबरीगणसद्गुणसंभृतकेलितले जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कटितटपीतदुकूलविचित्रमयूखतिरस्कृतचन्द्ररुचे प्रणतसुरासुरमौलिमणिस्फुरदंशुलसन्नखचन्द्ररुचे
जितकनकाचलमौलिमदोर्जितनिर्भरकुञ्जरकुम्भकुचे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते विजितसहस्रकरैकसहस्रकरैकसहस्रकरैकनुते कृतसुरतारकसङ्गरतारकसङ्गरतारकसूनुसुते सुरथसमाधिसमानसमाधिसमाधिसमाधिसुजातरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। एतावत्पर्यन्तमेव वयं पठितवन्तः। इदानीम् 18 श्लोकः। पदकमलं करुणानिलये वरिवस्यति योऽनुदिनं सुशिवे अयि कमले कमलानिलये कमलानिलयः स कथं न भवेत् तव पदमेव परं पदमित्यनुशीलयतो मम किं न शिवे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। इदानीं गतश्लोके वयं पठितवन्तः विजितसहस्रकरैकसहस्रकरैकसहस्रकरैकनुते कार्त्यवीर्यार्जुनस्य कथा तत्र। अनन्तरं कृतसुरतारकसङ्गरतारकसङ्गरतारकसूनुसुते तत्र तारकासुरवधं तदर्थं सुब्रह्मण्यस्य अथवा कुमारस्य तस्य कथा। सुरथसमाधिसमानसमाधिसमाधिसमाधिसुजातरते तत्र सुरथः अनन्तरं समाधि इति एकवैश्य एकक्षत्रियः तयोः द्वयोः कथा देवी भागवते विद्यमान सा कथा। एवं त्रिषु सन्दर्भेषु वयं त्रिषु कथासु देव्याः वैभवरूपे गतश्लोके 17 श्लोके वयं दृष्टवन्तः। इदानीम् आरम्भतः वयं पश्यामः चेत् एकः क्रमः अस्ति। आरम्भतः कथं करोति एक साधकस्य जीवनमेव तत्र वदति। आरम्भे आसुरिकशक्तीनां विषये वदति, अनन्तरं दैविकशक्तीनां विषये वदति, अनन्तरम् आसुरिकशक्तीनाम् उपरि दैविकशक्तीनां युद्धविषये वदति, अनन्तरं तत्र आसुरिकशक्तीनाम् उपरि दैविकशक्तीनां विजयविषये वदति। तदनन्तरं ये विजयं प्राप्तवन्तः तादृशदैविकशक्तयः कथं तस्य आघोषं तस्य उत्सवं कथम् आचरन्ति, अन्तरङ्गे तस्य अनुभवः कथं भवति इति वदति। तदनन्तरं देव्याः स्थानं यत्र देवी भवति तस् स्थानस्य वर्णनं करोति। वयं स्मरामः कदम्बवनवासिनी इति बकुलपुष्पस्य विषये उक्तवन्तः। तादृशरीत्या यत्र तस्याः स्थानं भवति, यत्र सा उपविशति तद् स्थानस्य वर्णनं कृतवन्तः। अनन्तरं तया सह काः शक्तयः भवन्ति इत्युक्ते यदा महिषासुरमर्दिनी यदा आगच्छति, यदा आविर्भवति, यदा अस्माकम् अन्तरङ्गे जन्म प्राप्नोति, तस्मिन् सन्दर्भे तया सह मातङ्गी तादृशभिन्नभिन्नमन्त्रदेवतानां विषये उक्तवन्तः। महाशबरी, मातङ्गी एवं भिन्नभिन्नदेवतानां विषये उक्तवन्तः। तदनन्तरम् इदानीं यदा
तस्याः सान्निध्यं यत्र भवति तत्र कथम् अनुभवः भवति इति विवरणं करोति. तदनन्तरं पुराणे अथवा उपनिषत्सु अथवा अन्यग्रन्थेषु विद्यमानकथाः अथवा देवीभागवते विद्यमान तस्याः कथाः तस्य विवरणं कृतवन्तः. इदानीं तस्याः मन्त्रविषये एव वदन्तः अग्रे आगच्छन्तः. कथं तस्याः स्वरूपं भवति, एकः साधकः कथं तां पश्यति इति अस्मिन् श्लोके वर्णनं करोति. पदकमलं करुणानिलये वरिवस्यति योनुदिनं सुशिवे. करुणानिलये, करुणायाः निलयः, करुणानिलयः इत्युक्ते स्थानं, गृहं. सम्पूर्णकरुणा कुत्र भवति तादृशं स्थानमस्ति सा. कस्मिन् स्थाने करुणा इति विकारः अथवा करुणा इति यद् वयं वदामः, दया इति यद् वदामः, सा करुणा कुत्र भवति तदेव सा करुणानिलये. अनन्तरं शिवे ताम् आह्वयति. करुणानिलये इति एकम् आह्वानं. तदनन्तरं हे शिवे इत्युक्ते भगवती एव शिवे. कमलानिलये पुनः वदति कमलानिलये. कमला इत्युक्ते वयं जानीमः पद्मं. पद्मे उपविशति. कमले, कमले सा उपविशति. कमलानिलये तस्याः निलयः अपि सा एव. इत्युक्ते कमलानिलय अस्ति सा. अनन्तरं सा कमला अस्ति. सर्ववेदान्तग्रन्थेषु अथवा एतादृशस्तोत्रेषु सर्वं यदा कदापि वयं बहुवारं द्रष्टुं शक्नुमः. पद्मपुष्पस्य अथवा कमलपुष्पस्य वर्णनं करोति. तस्य वैभवं किम्? एकं तु तस्य सौन्दर्यं. नेत्रेण सह तस्य वर्णनं करोति. कमललोचनः, कमललोचना इति वदति. कमल तादृशरीत्या तस्य दलः कथं भवति तादृशलोचनम् इति भवति. अथवा पादविषये यदा वर्णनं करोति तस्मिन् सन्दर्भे तस्य मृदुत्वम्, अनन्तरं तस्य एक रक्तवर्णः, रक्तवर्णः इत्युक्ते एक लघु रक्तवर्णयुक्त तस्य वर्णः, एतद्द्वयमपि स्वीकृत्य पादवर्णनं करोति. एवं सर्वेषां वर्णनसन्दर्भे भगवतः कृष्णस्य भवतु अथवा देव्याः भवतु, तेषां सर्वेषां वर्णनसमये वयम् एतस्य पुष्पस्य, कमलपुष्पस्य उपयोगं कुर्वन्ति. अनन्तरमपि तस्य बहुविधवैभवमस्ति किल. कमलपुष्पं कुतः जन्म प्राप्नोति? तद् पङ्कतः जन्म प्राप्नोति. पङ्क इत्युक्ते मड्. पङ्कात् जायते इति कारणेन पङ्कजम् इत्यपि एकं नाम अस्ति. तत्र पङ्कात् तदागच्छति, किन्तु तस्मिन् किञ्चिदपि पङ्कः न भवति, मालिन्यं तत्र न भवति. तद् अतिशुद्धं भवति, अतिकोमलं भवति, अतिमृदु भवति, अतिसुन्दरं भवति. किन्तु तत्र पङ्कस्य स्पर्शः अपि अस्ति इति वयं चिन्तयितुं न शक्नुमः. किन्तु तत् कुतः उद्भवति? पङ्कादेव आगच्छति. अथवा जले तिष्ठति. जले तिष्ठति चेदपि जलं तस्मिन् स्थातुं न शक्नोति. तत्र जलेन सह किञ्चिदपि सम्बन्धं विना जले स्थातुं शक्नोति. कथम् अस्मिन् संसारे अस्माभिः वासः करणीयः इति कमलपुष्पं द्योतयति. इत्युक्ते अत्रैव अस्माभिः जीवनं करणीयम्. इतः कुत्रापि वयं गन्तुं न शक्नुमः. किन्तु अत्र जीवनं कुर्मः वयं तस्मिन्नेव सन्दर्भे तत्र अस्माभिः लयः न प्राप्तव्यः. तस्मिन् वयं लयं प्राप्नुमः चेत् अस्माकम् अस्तित्वं यदस्ति तस्य नष्टं भवति. अस्तित्वस्य नष्टं विना वयम् अस्मिन्नेव लोके
कथं जीवनं करणीयम् इति कमलपुष्पम् अस्मान् सूचयति. तस्मादेव अत्र सर्वत्र पश्यतु, पदकमलं करुणानिलये वरिवस्यति योऽनुदिनं सुशिवे. प्रतिपदं तादृशकार्याणि सूचयति. अनन्तरम् अत्र कः अर्थः? पदकमलं करुणानिलये, हे करुणानिलये, करुणायाः आवासस्थानं, करुणायाः गृहं कुत्र अस्ति? भवती एव करुणायाः निलयमस्ति. भवत्याः सान्निध्यं कुत्र अस्ति? तत्र वयं करुणा वयम् अनुभोक्तुं शक्नुमः. हे शिवे, पदकमलं, भवत्याः पदकमलं यः अनुदिनम्, अनुदिनम् इत्युक्ते प्रतिदिनं, वरिवस्यति, वरिवस्यति इत्युक्ते अनुष्ठानम्, अनुष्ठानम् इत्युक्ते पूजादिकं यः करोति, भवत्याः पदकमलयोः पूजां यः करोति सः कथं भवति? अनुष्ठानं यः करोति, अनुष्ठानम् इति वयं पूर्वम् अपि दृष्टवन्तः, अनुष्ठानं कथं कथं कर्तुं शक्नुमः. अत्र देव्याः उपासना इति कारणेन अस्माभिः चिन्तितं पूर्वमेव, समयाचाररीत्या अपि कौलाचाररीत्या अपि देव्याः उपासनां कर्तुं शक्नुमः इति मार्गद्वयं पूर्वमेव उक्तवन्तः. यदा वयं कौलाचारमार्गेण उपासनां कुर्मः, तस्मिन् सन्दर्भे किं किं करणीयं? सर्वाणि वस्तूनि तत्र आवश्यकानि. सर्वाणि वस्तूनि इत्युक्ते उदाहरणार्थम् इदानीं यदा पूजां करोति इति चिन्तयतु. पञ्चोपचारपूजां करोति, देव्याः पञ्चोपचारपूजां करोति इति चिन्तयतु. कौलाचाररीत्या करोति चेत् जलं, गन्धं, पुष्पं, धूपं, दीपम्, एतानि पञ्चवस्तूनि वयम् अस्माकं पुरतः स्थापयामः. जलं, जलतत्त्वस्य कृते जलं स्थापयामः. गन्धं, गन्धस्य कृते वयं स्वाभाविकतया चन्दनं स्थापयामः. भूमि इत्यस्य गन्धवती पृथिवी इति अस्ति. तस्मात् भूमिः इति अस्ति, तस्य पार्थिवं यदस्ति तत् बोधयितुं गन्धयुक्तवस्तु, तदर्थं चन्दनं स्थापयामः. जलं, गन्धं, पुष्पं, पुष्पम् आकाशतत्त्वस्य निमित्तं वयं पुष्पं स्थापयामः. जलगन्ध पुष्प धूप दीप, एवं पञ्चवस्तूनि वयम् अस्माकं पुरतः स्थापयामः. तानि पञ्चभूतानि उपयुज्य एव अस्माकं शरीरस्य निर्माणं कृतमस्ति. पृथिवी, अप्, तेजस्, वायु, आकाशः. पृथिवी, अप्, तेजस्, वायु, आकाशं. पृथिवी इत्युक्ते भूमि, यद् पार्थिवमस्ति तद्. जलम्, अप् इत्युक्ते जलं, पृथिव्यप्, पृथिव्यप् तेजस् अग्नि, पृथिव्यप् तेजो वायुः, वायुः एव. आकाशः, शून्यस्थानं यदस्ति आकाशः. एवं पञ्चवस्तूनि उपयुज्य एव मनुष्यस्य शरीरस्य निर्माणं कृतं. तानि पञ्चवस्तूनि एव वयं पूजानिमित्तं वस्तूनि इति अस्माकं पुरतः स्थापयामः. अस्माकं पुरतः विद्यमानदेव्याः विग्रहः यत्र भवति, अग्रिमश्लोके तद् विग्रहविषये वदति. देवी विग्रहमपि वस्तुतया पञ्चभूतानि उपयुज्य एव तत्रापि निर्माणं कृतं. पञ्चभूतनिर्मितदेहयुक्तः अहं पञ्चभूतवस्तूनि उपयुज्य पञ्चभूतनिर्मितदेव्याः पूजां करोति. इत्युक्ते तत्र यदा वयं कौलाचाररीत्या तद् वयं कुर्मः, तस्मिन् सन्दर्भे सर्वाणि वस्तूनि उपयुज्य, पञ्चोपचारम् इति अत्यन्तसामान्यरीत्या प्रथमरीत्या, अनन्तरं षोडशोपचारपूजा अस्ति, सपरिवारपूजा अस्ति, एवम् अग्रे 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 गच्छति तत्. किन्तु पञ्च उपचारम् अत्यन्तं न्यूनरीत्या, अत्यन्तसामान्यरीत्या वयं कुर्मः चेत् एतानि पञ्चवस्तूनि आवश्यकानि. तानि सर्वाणि वस्तूनि एवं स्थापयित्वा
तस्याः पूजां करोति तदेव कौलाचाररीत्या करोति एतदेव समयाचाररीत्या करोति चेत् कथं करोति इत्युक्ते तत्र वस्तूनि न आवश्यकानि अस्माकम् अन्तरङ्गे विद्यमानचक्राणि इत्युक्ते मूलाधारं स्वाधिष्ठानं मणिपूरकम् अनाहतम् आज्ञा विशुद्धि सहस्रारपद्मपर्यन्तं तत्र मूलाधारे विद्यमानां शक्तिं मूलाधारे एव शक्तिः भवति तां शक्तिं ततः कुण्डलिनी शक्ति इति वदति तां शक्तिं ततः वयम् उत्थाप्य इत्युक्ते ततः अग्रे उपरि आनीय अस्माकं साधनया तथैव तत्र एव मूलाधारम् इति यद् वदति तदेव तत्र पृथिवीतत्त्वम् इति अस्ति पार्थिवं तत्त्वमस्ति पृथ्वी मूलाधारे तत्र एतदेव वयं साक्षात् सहस्रनाम स्तोत्रं स्वीकृत्य अथवा सहस्रनाम स्वीकृत्य पठामः चेत् सहस्रनाम्नि अपि वयम् एतत् द्रष्टुं शक्नुमः मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः एवम् एकैकमूलाधारतः आरभ्य कथम् उपरि आनेतव्यं मणिपूरकम् एकैकग्रन्थि विष्णुग्रन्थि रुद्रग्रन्थि तस्य सहस्रनाम स्वीकृत्य एकवारं पश्यन्तु कथं ततः अग्रे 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 आनयति प्रथमं पार्थिवतत्त्वतः उपरि आनयति मूलाधारम् अनन्तरं स्वाधिष्ठानमेव किन्तु मणिपूरकचक्रे एव जलस्थानम् इति वदति तस्मात् जलं मूलाधारतः पुनः मणिपूरकजलतत्त्वमपि कृत्वा स्वाधिष्ठानम् अग्नितत्त्वमपि कृत्वा उपरि नयति अनन्तरम् अनाहते मूलाधारं स्वाधिष्ठानं मणिपूरकम् अनाहतम् इति यदा हृदयस्थाने अथवा वक्षसि भिन्न अभिप्रायः अस्ति हृदये स्थाने अस्ति तत् चक्रम् इति केचन ग्रन्थेषु वदन्ति केचन वदन्ति अस्माकं वक्षस्थाने अत्र मध्यभागे अस्ति इति वदन्ति तद् भिन्नभिन्नस्थानेषु इति भिन्न आचार्याणाम् अभिप्रायः अस्ति इत्युक्ते हृदयस्थानमेव तद् हृदयपद्मम् इत्यपि तस्य अन्यनाम अस्ति मूलाधारे विद्यमानां तां शक्तिं ततः उपरि आनयामः उपरि आनाय्य अस्माकं हृदयपद्मं प्रति यदा आगच्छति हृदयपद्मे तस्याः पूजा करणीया हृदयपद्मे अनाहततः एव उपासना एतत् विषये वयं पूर्वं दृष्टवन्तः तस्मादेव कठोपनिषत् इति वदति किल मूलाधारं यदा भवति मूलाधारे चतुर्दलपद्मः भवति तत्र एकैक अक्षरं भवति एकैकदले एकैक अक्षरं भवति मूलाधारानन्तरं यदा स्वाधिष्ठानं भवति तत्र षड्दलपद्मः भवति तत्रापि एकैक अक्षरं भवति तदनन्तरं मूलाधारं स्वाधिष्ठानं मणिपूरकं यदा आगच्छति अष्टदलपद्मं तत्र आगच्छति तत्रापि एकैक अक्षरं लिखामः एकैक अक्षरं तत्र भवति मन्त्राक्षरं ततः अनाहतं प्रति यदा आगच्छति अनाहतचक्रे हृदयचक्रे यदा भवति तत्र द्वादशाक्षरी इति भवति द्वादश अक्षराणि भवन्ति द्वादशदलपद्म तत्र भवति वस्तुतया ततः एव उपासनायाः स्थानं मूलाधारे वा स्वाधिष्ठाने वा मणिपूरके वा उपासना नास्ति उपासनायाः आरम्भः उदरतः इत्युक्ते अथवा हृदयपद्म उदरोपासना इति बहु प्रसिद्धं तत् तस्मात् कठोपासना इति अन्यनाम अस्ति तस्मिन् विषये एव कठोपनिषदि वदति तत्र कानि अक्षराणि भवन्ति कातः ठापर्यन्तं कठ इति कठ उपनिषत् इति कातः ठापर्यन्तं विद्यमान अक्षराणि अस्माकं हृदयपद्मे भवति ततः एकः साधकः तत्रैव ईश्वरस्य अथवा तत्रैव भगवत्याः तत्रैव ध्यानं करणीयं मूलाधारे स्वाधिष्ठाने मणिपूरके तद् ध्यानस्य स्थानं नास्ति किन्तु हृदयपद्मतः
हृदयपद्मपर्यन्तं ताम् आनाय्य तत्र तस्याः उपासनां करोति, तत्र ध्यानं करोति। सः सम्प्रदायः, तत्र वस्तूनाम् आवश्यकता नास्ति, सः सम्प्रदायः एव समयाचारः इति वदति। तत्रापि पञ्च आधाराः भवन्ति, तस्मादेव तदपि एकः पञ्चोपचारम् एव। तत्र पञ्चविधसाम्यम् आवश्यकम्। अधिष्ठानसाम्यम्, अवस्थासाम्यम्, अनुष्ठानसाम्यं, रूपसाम्यं, नामसाम्यम्। एवं तत्र पञ्चविधसाम्यं भवेत्। कुत्र? यत्र समयाचाररीत्या वयं कार्यं कुर्मः तत्र। अधिष्ठानसाम्यम् इत्युक्ते चक्र, अधिष्ठानम् इत्युक्ते बेस्, तस्य चक्रं, चक्राणां साम्यं भवेत् तत्र। अनन्तरम् अवस्थासाम्यम्, अवस्थाद्वयमेव, एकं लास्यम् अथवा ताण्डवम्। यदा शिवस्वरूपे वयं पश्यामः तस्मिन् सन्दर्भे ताण्डवरूपं, यदा देवीस्वरूपे यदा वयं पश्यामः तस्मिन् समये लास्यम्। एवं चलनम् इति यदस्ति, अवस्था स्थितिः इति यदस्ति, तस्य द्विविधमेव चलनं भवति। एकं ताण्डवरीत्या भवेत् अथवा लास्यरीत्या भवेत्। एवं पञ्चविधसाम्यम्, अनुष्ठानसाम्यम्, अवस्थासाम्यं, रूपसाम्यं, नामसाम्यं, अधिष्ठानसाम्यं। प्रथमम् अधिष्ठानसाम्यम्, अवस्थासाम्यम्, अनुष्ठानसाम्यं, रूपसाम्यं, नामसाम्यम्। एवमेव पञ्चविध साम्यं भवति। तत्र समयाचाररीत्या करोति। यदा अहम् उक्तवान् पूर्वं, यदा वयं कौलाचाररीत्या कुर्मः तस्मिन् समये सर्वाणि वस्तूनि आवश्यकानि, मन्त्राक्षराणि आवश्यकानि, सर्वविध तस्य उपकरणानि आवश्यकानि। एतानि सर्वाणि बहिः स्थित्वा, इत्युक्ते तत्र श्रीचक्रम् इति यत् पद्मस्य निर्माणं करणीयं, तस्य गणना बहु सम्यक् गणना भवेत्, गणनायां कुत्रापि दोषः न भवेत्। एतादृश सर्वविधकार्याणि तत्र करणीयानि। तानि सर्वाणि कार्याणि कृत्वा एव तत् करणीयं। तत्र कुत्रापि दोषः भवति चेत् महादोषः इति वदन्ति। किन्तु यदा समयाचाररीत्या वयं तस्य पालनं कुर्मः तस्मिन् समये एतत् सर्वम् आन्तरिकम् अस्ति, आन्तरङ्गिकमस्ति। अस्माकम् अन्तःकरणे एव अस्माभिः करणीयं। चक्रनिर्माणं बहिः न करणीयम्। अस्माकम् अन्तरङ्गे एव चतुर्दल, षड्दल, अष्टदल, द्वादशदल, षोडशदल पद्मानि अस्माकम् अन्तरङ्गे एव भवति। तत्र विद्यमानाक्षराणि भवन्ति। तत्र तस्य सर्वस्यापि न्यासं कृत्वा अस्माभिः तत् करणीयं। तादृशपूजायाः सन्दर्भे तदेव वरिवस्यति। तादृश अनुष्ठानं यः करोति, योनुदिनं सुशिवे, अनुदिनम् इत्युक्ते प्रतिदिनं यः तद् करोति, हे शिवे पदकमलं करुणानिलये वरिवस्यति योनुदिनं सुशिवे। अयि कमले कमलानिलये कमलानिलयः स कथं न भवेत्। सः कथं कमलानिलयः न भवति इत्युक्ते कः अर्थः? सः निश्चयेन कमलानिलयः भवति इत्यर्थः। इत्युक्ते सः निश्चयेन भगवत्याः समीपं प्राप्नोति अथवा भगवत्या सह भवति। कमलानिलयः एव भगवती अपि कमलानिलया अस्ति। सः अपि यः तस्याः भक्तः अस्ति सः अपि कमलानिलयः भविष्यति। इत्युक्ते भगवत्याः स्थानं यत्र भगवती अस्ति तया सह सायुज्यं प्राप्नोति इत्यर्थः किल। प्रथमं सामीप्यं प्राप्नोति, अनन्तरं सारूप्यं प्राप्नोति, अनन्तरं सायुज्यं प्राप्नोति। प्रथमं समीपं गच्छति, तदा अनन्तरं समानं रूपं प्राप्नोति, तदनन्तरं सायुज्यं प्राप्नोति, तस्मिन्नेव लयं प्राप्नोति। तदेव कमलानिलयः सः कथं न भवेत्, सः कथं कमलानिलयः न भवति इत्यर्थः। इत्युक्ते निश्चयेन सः अपि कमलानिलयः भवति। सः भगवत्याः सान्निध्यम् अथवा सायुज्यं सः प्राप्नोति, तया सह भविष्यति इत्यर्थः।
पश्यतु पदकमलं करुणानिलये वरिवस्यति योऽनुदिनं सुशिवे अयि कमले कमलानिलये कमलानिलयः स कथं न भवेत्। अनन्तरं तव पदमेव परं पदमित्यनुशीलयतो मम किं नु शिवे किं न शिवे। जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। अत्र कथं वदति? तव पदमेव परं पदम् इति अनुशीलयतः मम किं न शिवे। अहं कथं तद् स्थानं न प्राप्नोति? अहम् इत्युक्ते अत्र भक्तः, यः भक्तः अस्ति, यः एतस्य स्तोत्रस्य पारायणं बहु श्रद्धया यः करोति अथवा यः देव्याः उपासनां करोति, एतस्य स्तोत्रस्य पारायणमपि देव्याः उपासना एव, तस्मादेव अहम् एवम् उक्तवान्। एतस्य स्तोत्रस्य किञ्चित् ज्ञानेन इत्युक्ते किञ्चित् अर्थं वयम् अवगच्छामः। अधुना अर्थावगमनद्वारा अस्माकं भावः अपि आगच्छेत्। भावयुक्तं यदा वयं स्तोत्राणि वदामः, वयं मन्त्रसाधनायाः फलं वयं प्राप्नुमः। वस्तुतया अस्मिन् श्लोके अथवा अस्मिन् स्तोत्रे सम्पूर्णतया देव्याः उपासनायाः विषये वदति। इत्युक्ते श्रीविद्या उपासनायाः विषये वदति। षोडशाक्षरी तस्याः उपासनायाः विषये एव अत्र सम्पूर्णतया षोडशाक्षरी मन्त्रः। सः मन्त्रः एव अत्र अस्ति। वयं सौन्दर्यलहरी मध्ये आनन्दलहरी इति अस्ति। आनन्दलहरी मध्ये 31 वा 32 तमश्लोके अपि सम्पूर्णमन्त्रं सः तत्र लिखितवान्। प्रथमाक्षरमस्ति क, कथं तद् उपयुज्य तत् सः श्लोकः अस्ति, भवन्तः स्वीकृत्य द्रष्टुं शक्नुवन्ति। 31 अथवा 32 तमश्लोके क एल ह्रीम् इति तस्य एकैक अक्षराणि भवन्ति। वस्तुतया मन्त्रस्य तादृश कथनं न करणीयं, कारणं मन्त्रस्य प्रथमं तस्य उपदेशः आवश्यकः, द्वितीयं तस्य मात्रा, तस्य स्थानं, तत्सर्वं बहु प्रधानमस्ति। वयं जानीमः संस्कृते स्वाभाविकतया एव एकैक अक्षरस्यापि एकैकस्थानं भवति। सामान्यं वैखरी अक्षराणामेव वयं वदामः किल, अकुहविसर्जनीयानां कण्ठः, इचुयशानां तालु, ऋटुरषाणां मूर्धा, उपूपद्मानीयानाम् ओष्ठः, अन्तवर्गस्य दन्तः। एवम् इतः आरभ्य अ, अनन्तरं कवर्गः कण्ठः। केवलम् आ इति उच्चारणं कृत्वा पश्यतु, वयम् अवगन्तुं शक्नुमः कण्ठतः एव आगच्छति। किन्तु इ इति करोतु, तालुतः आगच्छति किञ्चित् अग्रे। एवम् उ इति दृष्ट्वा पश्यतु, इतः आगच्छति। एवम् एकैकं व्यञ्जनाक्षराणि स्वीकरोतु। क कण्ठतः आगच्छति, च तालुतः आगच्छति, ठ मूर्धतः आगच्छति, त दन्ततः आगच्छति, प ओष्ठतः आगच्छति। सम्पूर्णं क च ट त प सर्वमपि सर्वस्यापि एकैकस्थानं भवति। तस्मिन् स्थाने एव तस्य उच्चारणं करणीयमिति अस्ति। केवलं स्थानं न, तस्य प्रयत्नः अपि भवति। इत्युक्ते इदानीं क इति तस्य एकः प्रयत्नः, ख इति द्वितीयप्रयत्नः, एवमेव उपरि अधः अथवा अनुनासिकम् अननुनासिकम् एवं भिन्नभिन्नरीत्या अक्षराणां स्थानम् अथवा तस्य प्रयत्नः एतादृश सर्वमपि युज्य अनन्तरं ऋषि छन्दस् मन्त्रः इत्युक्ते एकः मन्त्रः यदा भवति तस्य मन्त्रस्य ऋषिः छन्दस् इति अपि भवति। इत्युक्ते कः तद् मन्त्रं दृष्टवान् सः एव ऋषिः, मन्त्रद्रष्टा ऋषयः इति वदन्ति। मन्त्रं यः दृष्टवान् इत्युक्ते कः अर्थः तत्र, यः अनुभूतवान्, मन्त्रस्य अनुभूतिः यस्य प्रथमम् अभवत्,
इदानीं वयं जानीमः पञ्चाक्षरमन्त्रमस्ति ॐ नमः शिवाय इति, तद् वैदिकमन्त्रमस्ति। गायत्रीमन्त्रमस्ति, तद् वैदिकमन्त्रमस्ति। सर्वमन्त्राः वैदिकमन्त्राः न, किन्तु पञ्चाक्षरं गायत्री सर्वं वैदिकमन्त्रमस्ति। तत्र वदति एकैक इदानीं गायत्रीमन्त्रं चेत् विश्वामित्र ऋषिः गायत्रीछन्दः, तस्य छन्दस् इत्युक्ते तस्य मीटर्, तस्य बहु प्राधान्यमस्ति। छन्दः किमर्थं वदति, अथवा ऋषिस्मरणं कृत्वा एव अस्माभिः मन्त्रकथनं करणीयं, तादृशमेव अत्र षोडशाक्षरी मन्त्रं यदा मन्त्ररूपेण वयं वदामः तस्मिन् समये तस्य सर्वस्यापि अवगमनम् आवश्यकं, तस्य पालनम् आवश्यकं। किन्तु अत्र तत्सर्वं न जानाति इति चिन्तयतु। वयम् एतस्य स्तोत्रस्य पारायणं कुर्मः चेत्, अथवा ललितासहस्रनाम पारायणं कुर्मः चेत्, अथवा सौन्दर्यलहरीं पठामः चेत्, तत्र सर्वत्र एतस्य मन्त्रस्य स्थापनम् अस्माकम् आचार्याः कृतवन्तः सन्ति। तस्य गुणः एतेन अपि वयं प्राप्तुं शक्नुमः। अत्र पश्यतु, तव पदमेव परं पदमित्यनुशीलयतो मम किं न शिवे, किं न प्राप्नोति अहं शिवे, हे शिवे, शिवे इत्युक्ते भगवतीम् आह्वयति, हे शिवे तव पदमेव परं पदम् इति। परं पदम् इत्युक्ते अत्यन्तं श्रेष्ठं पदम्, अत्यन्तं श्रेष्ठं स्थानम् इत्युक्ते अन्तिमं स्थानं यत् प्राप्तव्यं तद् अन्तिमं परम् इति वदति। तदेव संख्याविषये वदति किल, परम् इत्युक्ते अत्यन्तम् अग्रिमं विद्यमानं, तदनन्तरम् अन्यत् किमपि नास्ति इति, तदेव परं स्थानमस्ति। परं पदम् अन्तिमं जीवनस्य अन्तिमक्षणे अथवा जीवनस्य लक्ष्यं किमस्ति, परं किमस्ति, भवत्याः पदमेव, भवत्याः पदम् एव प्राप्तव्यमस्ति। तव पदम् एव परं पदम् इति प्राप्तव्यं, तदेव अहं किं कुर्वन् अस्मि, प्रतिदिनम् अहं तस्यैव उपासनां कुर्वन् अस्मि। भगवत्याः चरणारविन्दयोः यः शरणं प्राप्तवान् तस्य विषये वदति। तव चरणं शरणं न, तव पदमेव परं पदमित्यनुशीलयतु, सः एव मम शीलः। कः शीलः, भगवत्याः पादकमलयोः पूजा, भगवत्याः पादकमलयोः शरणागतिमहं प्राप्तवान्। तत्र एव सर्वदा अहं तस्याः एव स्मरणं करोमि, तस्याः एव पूजां करोमि, सदा सर्वदा तत्रैव यः शरणं प्राप्तवान् तस्य किं शीलयतो मम किं न शिवे, किं न भवति मम इत्युक्ते सर्वमपि अहं प्राप्नोमि। तव पदमेव परं पदमित्यनुशीलयतो मम किं न शिवे। अनन्तरं जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। तादृश हे महिषासुरमर्दिनि जय जय, रम्यकपर्दिनि शैलसुते, अत्यन्त सुन्दर केशयुक्ता, अत्यन्त सुन्दर केशयुक्ता शैलपुत्री इत्युक्ते पर्वत राजपुत्री सा महिषासुरमर्दिनी, तस्याः जयः भवतु, जयः भवतु, जय जय। अनन्तरम् अग्रिमश्लोकं पश्यामः। कनकलसत्कलसिन्धुजलैरनुषिञ्जति ते गुणरङ्गभुवम्, भजति स किं न शचीकुचकुम्भतटीपरिरम्भसुगानुभवम्। तव चरणं शरणं करवाणि सतामरवाणि निवासि शिवम्। जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। कथं वदति, तस्याः पदकमलविषये यदा उक्तवन्तः अत्र तस्याः विग्रहस्य विषये तत्र कथम् अभिषेकं करोति इत्युक्ते तस्याः विग्रहम् अस्माकम् अन्तरङ्गे
यदा उपासकः भवति, यदा साधकः भवति, एतावत् तस्याः विषये पठित्वा तस्य विषये अर्थं ज्ञात्वा तदनन्तरं भावनया ताम् अन्तरङ्गे यदा सः प्रतिष्ठां करोति तादृशविग्रहः कनकलसत्कल सिन्धुजलैरनुषिञ्चति ते गुणरङ्गभुवं. कथं भवति तत्र कनकलसत्कल भिन्नरीत्या आचार्याः तस्य अर्थं वदन्ति. एकं तु वदति कनक इत्युक्ते स्वर्णवर्णजलं, कनकलसत्कल सिन्धुजलैरनुषिञ्चति, तेन तस्याः विग्रहस्य किं करोति, षिञ्चति, तत्र सिञ्चति. सिञ्चति इत्युक्ते तत्र तस्य उपरि स्थापयति. यदा देव्याः विग्रहस्य उपरि यदा अथवा देवीं यदा स्नापयति अथवा तत्र यदा अभिषेकं करोति, तत्र अभिषेकानन्तरं तद् जलं यदा आगच्छति, तद् जलं कथं स्रवति, कथं भवति इति वदति. तस्य कनकलसत् इत्युक्ते अत्यन्तसुवर्णवर्णयुक्तमस्ति. अथवा यदा अस्तमनसूर्यः यदा भवति अथवा यदा सूर्यस्य वर्णः इत्युक्ते यदा ध्येयः सदा सवितृमण्डलमध्यवर्ती इति वयं गायत्री ध्यानं यदा कुर्मः, तादृश एक ज्योतिः इत्युक्ते यदा उदये भवति अथवा अस्तमये भवति तादृशसूर्यस्य रक्तवर्णयुक्त तादृशवर्णः अथवा कनक इत्युक्ते भिन्नभिन्न अर्थः अस्ति, अथवा सुवर्णवर्णयुक्तः इति तादृशवर्णयुक्तजलेन तस्याः अभिषेकः भवति इति अर्थः. भजति स किं न भजति स किं न शचीकुचकुम्भतटी परिरम्भ सुखानुभवम्. अत्र शची इत्युक्ते इन्द्राणी, शचीकुचकुम्भ तटीपरिरम्भ सुखानुभवम् इत्युक्ते इन्द्राणी तस्याः स्तनयोः कटीतट तस्य परिरम्भणं कः करोति, इन्द्रः. इत्युक्ते इन्द्राण्या सह यः सुखम् अनुभवति अथवा इन्द्राण्या सह यदा जीवनं करोति इत्युक्ते इन्द्रपदवी, सः तादृशपदवीं प्राप्नोति. भजति कः, यः देव्याः उपासनां करोति, यः देव्याः अभिषेकं कृत्वा देव्याः उपासनां करोति, सः तद् स्थानं प्राप्नोति, इन्द्रपदवीं सः प्राप्नोति इत्यर्थः. अनन्तरं तव चरणं शरणं करवाणि न तामरवाणि निवासि शिवम्. तव चरणं, भवत्याः पादकमलयोः शरणं यः प्राप्नोति, यः भवत्याः नमस्कारं करोति, यः भवत्याः साधनां करोति, न तामर न त अमर, अमरवाणी, अमरवाणी इत्युक्ते सरस्वती इत्यर्थः, निवासि शिवं, तस्य अन्तरङ्गे यः भवत्याः उपासनां करोति तस्य अन्तरङ्गे सरस्वती वाणी निवसति इत्युक्ते तस्य विद्या भवति इत्यर्थः. अत्र पश्यतु, इन्द्रपदवीं सः प्राप्नोति इति यदा वदति, इन्द्रपदवीद्वारा किं प्राप्नोति इति वदति. यदा इन्द्रपदवीं प्राप्नोति सर्वविध ऐश्वर्यम्, इन्द्रः कीदृशं सुखम् अनुभवति तद् सूचयितुमेव तत्र तादृशप्रयोगं कृतवन्तः. किं भजति स किं न शचीकुचकुम्भतटीपरिरम्भ सुखानुभवं. तादृशसुखानुभवम् इन्द्राण्या सह तादृशसुखानुभवं यः प्राप्नोति इन्द्रः इत्युक्ते यस्य तादृश अत्यन्तसुन्दरं जीवनम्, अत्यन्तसुखमयं जीवनं यद् अस्मिन् लोके स्वर्गं यद् प्राप्तव्यम् इति चिन्तयन्ति तादृशसुखविषये उक्तवन्तः तत्र. तदनन्तरं तस्य केवलं
तादृश ऐश्वर्यं केवलं न, ऐश्वर्यमपि भवति, ऐश्वर्येण सह तस्य किं भवति, ऐश्वर्येण सह तस्य ज्ञानमपि भवति। तदेव तव चरणं शरणं करवाणि न दामर अमरवाणि निवासि शिवम्, अमरवाणी इत्युक्ते सरस्वती, तस्मिन् सा निवसति इति अपि अर्थः। इत्युक्ते तस्य ऐश्वर्यमपि जीवने, तस्य वेल्त् अपि भवति, ऐश्वर्यमपि मिलति, सर्वविध ऐश्वर्यमपि मिलति, तेन सह तस्य ज्ञानमपि भवति। एतद्वयमपि तस्मिन् भवति इत्यर्थः। पश्यतु, भगवत्याः उपासनां करोति चेत् किं किं मिलति इति वदति। एतस्य समापनं प्रति यदा गच्छति, इतोपि श्लोकद्वयमेव अस्ति, एकस्मिन् वर्गे वयं समापयितुं शक्नुमः। कथं तत् नयति इति चिन्तयतु। एतत् अनुक्त्वा वदति, इत्युक्ते एतस्य स्तोत्रस्य पारायणं करोति चेत् षोडशाक्षरी मन्त्रसाधनां यः करोति सः तदेव फलम् अत्रापि समानं फलम् अत्रापि प्राप्नोति इति कविः अनुक्त्वा सः वदति। पश्यतु, अत्र भिन्नभिन्न सन्दर्भे तादृश्याः भाषायाः प्रयोगमपि करोति। स कथं न भवेत्, अनन्तरम् अत्र किं न शिवे, मम किं न शिवे इत्युक्ते भाषामपि पश्यतु, तादृश न वदति। कथं स न भवेत्, स कथं न भवेत् इत्युक्ते कः अर्थः, सः कथं न भवति इत्युक्ते भवति इत्यर्थः। एवमेव सः अत्र न वदति, किन्तु तेन सह एतस्य पारायणं करोति चेत् वयं तां स्थितिं प्राप्तुं शक्नुमः। पश्यतु, पूर्वं समाधिसुरथः तेषां कथाम् उक्तवन्तः, अनन्तरं स्कन्दस्य कथाम् उक्तवन्तः, तारकासुरस्य तादृशशक्तियुक्तसुरस्य अपि हननं कथं करणीयं, कार्तवीर्यार्जुनस्य कथाम् उक्तवन्तः। एवम् उक्त्वा उपासकः तस्य अन्तरङ्गे कथं भगवत्याः स्वरूपं पश्यति, कथं तस्य आत्मविश्वासः भवेत् अग्रे गन्तुं, सः किं किं तेन प्राप्नोति इति एतस्मिन् श्लोके, इत्युक्ते अथवा श्लोकद्वये वदति। 18-19 श्लोकेषु अत्र एतस्य कनकलसत्कला इत्यस्य अन्येपि एकः अर्थः, कनकलसत्कला इत्युक्ते नागपुष्पम् इत्यपि केषुचित् ग्रन्थेषु दृश्यते। नागपुष्पम् इति एकपुष्पस्य विषये अत्यन्तविशिष्ट औषधयुक्त एकपुष्पमस्ति नागपुष्पम् इति। तस्य विषये कारणं भिन्नभिन्नवृक्षाणां विषये वयं दृष्टवन्तः। लोध्रवृक्षः इति वयं पूर्वं दृष्टवन्तः, कदम्बवनम् इति दृष्टवन्तः, हिमालयस्य बगुलपुष्पम् इति दृष्टवन्तः, अत्र नागपुष्पम् इति वदति। भिन्नभिन्नवृक्षाणाम् अथवा भिन्नभिन्न औषधानां भिन्नभिन्नपुष्पाणाम् अपि अत्र उल्लेखनमस्ति। तादृशरीत्या अपि कनकलसत्कलसिन्धुजलैरनुषिञ्चति ते गुणरङ्गभुवम् इत्युक्ते नागपुष्पमिश्रितजलेन यदा अभिषेकं करोति इत्यपि अर्थः वक्तुं शक्नुमः। आहत्य अद्य वयम् एतस्मिन् श्लोके अथवा एतत् श्लोकद्वये वयं तस्याः पदकमलयोः शरणागतिं यः प्राप्नोति भक्तः, सः किं किं प्राप्नोति, सः कीदृशम् ऐश्वर्यं प्राप्नोति इति एकः फलश्रुति इत्यपि वयं वक्तुं शक्नुमः। तस्मिन् विषये वदति। द्वितीयम् अनुष्ठानं यदा करोति, वरिवस्यति योनुदिनं सुशिवे इति उक्त्वा यदा अनुष्ठानं करोति, यदा कथं तस्याः अनुष्ठानं करणीयम् इत्युक्ते कथं तस्याः पूजा करणीया, कौलमार्गद्वारा वा अथवा समयाचारद्वारा वा तस्याः पूजां यः करोति सः समयाचाररीत्या करोति अथवा केनापि मार्गेण यदा करोति सः किं किं प्राप्नोति, कथं प्राप्नोति, कथं तस्याः पूजा करणीया, करोति चेत् किं प्राप्नोति, कीदृशम् ऐश्वर्यं प्राप्नोति, कीदृशं ज्ञानं प्राप्नोति, एतादृशकार्याणि श्लोकद्वये वदति। वयम् एकवारम् एतत् श्लोकद्वयम् उक्त्वा अनन्तरं समापयामः।
പദകമലം കരുണാനിലയേ വരിവസ്യതി യോനുദിനം സുശിവേ അയി കമലേ കമലാനിലയേ കമലാനിലയസ്സ കഥം ന ഭവേത് തവ പദമേവ പരം പദമിത്യനുശീലയതോ മമ കിം ന ശിവേ ജയ ജയ ഹേ മഹിഷാസുരമർദിനി രമ്യകപർദിനി ശൈലസുതേ കനകലസത്കലസിന്ധുജലൈരനുഷിഞ്ചതി തേ ഗുണരംഗഭുവം ഭജതി സ കിം ന ശചീകുചകുംഭതടീ പരിരംഭസുഖാനുഭവം തവ ചരണം ചരണം കരവാണി ന താമരവാണി നിവാസി ശിവം ജയ ജയ ഹേ മഹിഷാസുരമർദിനി രമ്യകപർദിനി ശൈലസുതേ. വയം സമാപയാമः.